हरिः ओम्। ॐ श्री गुरुभ्यो नमः। अथ श्रीमन्नारायणीयं द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ पवन्नाम युते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक्वत् स्मृतिवासना बलात् जुह्वावनारायण नामकं सुतम् दुराशयस्यापि तदा त्वनिर्गता त्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजा पीतपटा मनोहराः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमि निवारितास्ते च भवज्जनैः सदा तदीयपापन् निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भोदण्ड नमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे स्मृतिस्मृतिभ्या विहिता व्रतादयः पुनन्ति पापन्न लुलन्ति वासनाम् अनन्तसेवा तु निकृन्तति त्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनम् दहत्य घौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधन् गतान् इति प्रभो त्वत्पुरुषा बभाषिरे इतीरितैर्याम्य भटैरसाकृते भवत्पटानां च गणेति रोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानि शिक्षदुच्चकैः तदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीयम् अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्न परो हि दक्षः त्वत्सेवनौ व्यधित सर्ग विवृद्धि कामः आविर्बभूविथ तदालसदष्टबाहुः तस्मै वरं ददिथतां च वधूमसिक्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्पृशिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः
तत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वचैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्य दवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदर्श सुतस्य जीवम् तस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा तदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्धाप्यकुण्ठमतिरन्वभजत् भजन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण भद्दनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतोऽनुतिभिः प्रसन्नाः दत्त्वा तत्त्वमनुगृह्य तिरोदधाथ त्वद्भक्तमौलीरतसोऽपि लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं स्वरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गचारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेव तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।